श्रीमद् रामायणे सुन्दरकाण्डे द्विचत्वारिंशः सर्गः। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूस्त्राससम्भ्रान्ताः सर्वे लङ्कानिवासिनः। पितृत्वाच्च भयत्रस्ता विनेदुर्मृगपक्षिणः। रक्षसां च निमित्तानि क्रूराणि प्रतिबेधिरे। ततो गतायां निद्रायां राक्षस्यो विकृताननाः। तद्वनं तदृशुर्भग्नं तं च वीरं महाकपिं। सता दृष्ट्वा महाबाहुः महासत्त्वो महाबलः चकारसु महद्रूपं राक्षसीनां भयावहं। ततस्तं गिरिशङ्काशम् अतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा बप्रच्युर्जनकात्मजां। कोऽयं कस्य कुतो वायं किं निमित्तं इहागतः। कथं त्वया सहानेन संवादकृत इत्युत। आचक्ष्वनो विशालाक्षी मा भूत्ते सुभगे भयं। संवादम् असितापाङ्गे त्वया किं कृतवान् अयम्। अदाब्रवीत् तदा साध्वी सीता सर्वाङ्गसुन्दरी। रक्षसां कामरूपाणां विज्ञाने मम का गतिः। यूयमेवाभिजानीत योऽयं यद्वा करिष्यति। अहिरेव ह्यहेपादान् विजानाति न संशयः। अहमप्यस्य भीतास्मि नैनं जानामि कोऽन्वयं। वेद्मि राक्षसमेवैनं कामरूपिणमागतं। वैदेह्या वचनं श्रुत्वा राक्षस्यो विधृतादिशः। स्थिता काचित् गता काचित् रावणाय निवेदितुं। रावणस्य समीपे तु राक्षस्यो विकृताननाः विरूपं वानरं भीमम् आख्यातुम् उपचक्रमुः। अशोकवनिगा मध्ये राजन् भीमवपुः कपिः। सीतया कृतसंवादः तिष्ठत्यमितविक्रमः। न च तं जानकी सीता हरिं हरिणलोचना। अस्माभिर्बहुधा पृष्टा निवेदयितुमिच्छति। वासवस्य भवेद्दूतो दूतो वैश्रवणस्य वा। प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया। तेन तव अद्भुतरूपेण यत्तत् तव मनोहरं। नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनं। न तत्र कच्चिदुद्देशो यस्तेन न विनाशितः। यत्र सा जानकी सीता स तेन न विनाशितः। जानकी रक्षणार्थं वा श्रमाद्वा नोपलक्ष्यते। अथवा श्रमस्तस्य सैव तेनाभिरक्षिता। चारुपल्लवपुष्पाढ्यं यं सीता स्वयमास्थिता। प्रवृद्धः सिंशपावृक्षः स च तेनाभिरक्षितः। तस्योग्ररूपस्योग्रं त्वं दण्डमाज्ञातुमर्हसि। सीता सम्भाषिता येन तद्वनं च विनाशितं। मनः परिगृहीतां तां तव रक्षो गणेश्वर। कः सीतामभिभाषेत यो न स्यात् त्यक्तजीवितः। राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः हुदाग्निरिव जज्वाल कोपसंवर्तिते क्षणः। तस्य क्रुद्धस्य नेत्राभ्यां प्रापदन्नस्रबिन्दवः। दीप्तायामिव दीपाभ्यां साशिषस्नेहबिन्दवः।
आत्मनः सदृशान् सूरान् किङ्करान् नाम राक्षसान् व्याधिदेशमहातेजा निग्रहार्थं हनूमतः तेषाम् 80,000 किङ्कराणां तरस्विना निर्ययुर्भवनात् तस्मात् कूडमुद्गरपानयः महोदरा महादंष्टा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः ते कपिं तं समासाद्य तोरणस्थम् अवस्थितम् अभिपेदुर्महावेगाः पतङ्गा इव पावकम् ते गदाभिर्विचित्राभिः परिगैः काञ्चनाङ्गदैः आजग्नुर्वानरश्रेष्ठं शरैश्चरदित्यसन्निभैः शरैश्च आदित्यसन्निभैः ते गदाभिर्विचित्राभिः परिगैः काञ्चनाङ्गदैः आजग्नुर्वानरश्रेष्ठं शरैश्च आदित्यसन्निभैः मुद्गरैः पट्टसैः शूलैः प्रासतोमरशक्तिभिः परिवार्य हनूमन्तं सहसा तस्तुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षिता वा विद्यलाङ्गूलं ननाद च महास्वनं स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः दृष्टमा स्फोटयामास लङ्कां शब्देन पूरयन् तस्य आस्फोटितशब्देन महता चानुनादिना पेतुर्विहङ्गा गगनात् उच्चैश्चेदमघोषयत् जयति अधिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धात्तो गमिष्यामि मिषतां सर्वरक्षसां तस्य सन्नादशब्देन ते भवन् भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघविहोन्नदम् स्वामि सन्देशनिःशङ्गाः ततस्ते राक्षसा कपिं चित्रैः प्रहरणैर्भीमैः अभिभेदुः सहस्रशः शतैः परिवृतः शूरैः सर्वदः स महाबलः आससादाय सम्भीमं परिघं तोरणाश्रितं शतं परिघमादाय जघान च निशाचरान् स पन्नगमिवादाय पुरन्तं विनतासुतः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सहत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरः तोरणं समुपाश्रितः ततस्तस्माद् भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणाय न्यवेदयन् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समाधितेषा प्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 40 सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय।
सद्गुरुनाथ महाराज की जय।